राधा वृंदावन चंद्र भगवान की जय। ग्रंथ राशि श्रीमद्भगवद गीता मात की जय। भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय वंदेहम श्रीगुरु श्रीयुतपदकमल श्रीगुरु वैष्णवांश श्रीरूपम साग्रजातम सहगण रघुनाथ वितंतम सजीवम साद्वैतम सावधूतम परिजन सहितम कृष्ण चैतन्य देवम श्री राधा कृष्णपादां सहगण ललिता शीर्षाखावृताश्च हे कृष्णा करुणा सिंधु दीनबंधु जगत्पति गोपेश गोपिका कांता राधा कांत नमोस्तुते कांचन गौरंगी राधे वृंदावनेश्वरी विश्वभानुसुते देवी प्रणमामि हरि प्रिय शुद्धाकल्पतरुभ्यश्च कृपासिन्धुभ्यैव च पतितनां पावनेभ्यो वैष्णवेभ्यो नमो नमः जय कृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधार श्रीवासादि गौर भक्तवृन्द हरे कृष्णा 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 हरे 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 राम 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 हरे हरे ग्रंथ श्रीमद् भगवद्गीता मास की जय। अति पावन पुरुषोत्तम मास की जय। अथ अर्जुन विशाल योगो नाम प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः वामका पाण्डवाश्चैव किं कुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च ध्रुवश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् उरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम नायका मम सैन्यस्य सन्ध्यार्थं तान् ब्रवीमि ते
भवांगीश्वश्च कर्णश्च कृपश्च समिदिञ्जय अश्वत्थामाभिकर्णश्च सोमदस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रणाः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्रिदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जन्नयन् हर्षं कुरु वृद्ध पितामह श्रीमनादं विनद्योचय शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च वैर्यश्च प्रणवानक गोमुखा सहसैवाव्यमन्यन्त सशब्दस्तु मुलोभव ततः श्वेतैर्भयर्युक्ते महतिस्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतौ पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पाण्ड्रं दद्मौ महाशङ्खं भीमकर्मा मृगोदर अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सह दैवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः श्रीखण्डी च महारथः दृष्टद्युम्नौ विराटश्च सात्यकिश्चापराजितः द्रुवदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खान् दद्मा पृथक् पृथक् सर्वोषोद्धातराष्ट्राणां हृदयानि व्यधारयात् नभश्च पृथिवीं चैव तुमुलोभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिद्विजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्वापय मे च्युत यावदेतान् निरीक्षेऽहं योधुकामानवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे युत्समानं स्वेक्षेऽहं य एते अत्र समागता धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुराकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तम भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतं समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थ पित्रन्नथ पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सखींस्तथा शशुरान् स्वहदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कान्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विशीलनन्तिदम् अब्रवी अर्जुन उवाच ग्रीष्मे मम सजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति विपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात्
कक्षैव परिदमियते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राजं सुखानि च किं नो राजेन गोविन्द किं भोगजीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणस्त्यक्त्वा धनानि च आचार्या पितरा पुत्रा तथैव च पितामह मातुला शशुरा पौत्रा श्याला सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि न तोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो महि कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् अत्वरिणातात् आततायिनः तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स बान्धवान् स्वजनं हि च कथं हत्वा सुखिनः श्याम माधव यद्यप्येते न पश्यन्ति लोभोपाहतचेतसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पातकं कथं न हेयम् अस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवार्ष्णेय जायते मरणशङ्कर शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रिया दोषैरैते कुलज्ञानं वर्णशङ्करकारकै उत्सादन्ते जातिधर्मा कुलधर्माश्च शाश्वता उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज सुखलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्तार्जुनः सङ्ख्ये रथोपस्तपुपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः अथ साङ्ख्ययोगो नाम द्वितीयोऽध्यायः सञ्जय उवाच तं तथा कृपया विष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तं निदं वाक्यम् उवाच मधुसूदन श्रीभगवानुवाच कुतस्वाकश्मदमिदं विषमे समुपस्थितम् अनायजुष्टं अस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैर्यं मास्मगमः पार्थ
नैतद्वयमुपपद्यते शूद्रं हृदयदार्बल्यं रक्तोत्तिष्ठपरन्तप अर्जुन उवाच कथं भीष्मं अहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरुर्महत्वा हि महानुभावान् श्रेयो भुक्तं भैक्षमपीह लोके अत्वार्थकामांसु गुरुमिहैव भुञ्जीय भोगान् रुदिरः प्ररिक्तम् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयु यानेव हत्वा न जिरे विश्राम देव स्थिता प्रमुखे दार्तराष्ट्रा कार्पण्यदोषोपहत स्वभाव पृच्छामि त्वं धर्म सम्मूढचेता यच्छ्रेयसानिश्चितं ब्रूहि तन्मे शिष्यस्ते हं शादिमां त्वां प्रपन्नम् न हि प्रपश्यामि महामनोध्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् उवाच भूमावसपत्नमृतं राज्यं सुराणाम् अभिजाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुणाकेशपरन्तप नयोस्याति गोविन्दम् उक्त्वा तुष्टिं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विशीदन्तम् इदं वच श्रीभगवानुवाच अशोच्यान्नन्वशोचस्त्वम् प्रज्ञावादांश भाषसे गतासु न गतासुश्च नानुशोचन्ति पण्डिता न द्वेवाहं जातु नासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरः प्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदा आगमापायिनो नित्या तांस्तितिक्षस्व भारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृतत्वाय कल्पते न सतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टवन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततम् विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युद्यस्य भारत य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते मिल्यते वा कदाचिन् नायं भूत्वा भवितावान् भूय अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वीदा विनाशिनं नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि ग्रहणाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नयनं सिन्ध
विघ्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं प्रजयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं अध्यायोऽयं अग्रेद्यो शेष एव च नित्यः सर्वगतः स्थाणो अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचतिमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु दुर्वं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्य आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वा येनं वेद न चैव कश्चित् देहि नित्यं नवद्योऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मम् अपि चावीक्ष्य न विकम्पितुमर्हसि धर्म्यादियुद्धाश्रेयो अन्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वं मिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्ययां सम्भावितस्य चाकीर्ति मरणादतिरिच्यते भया दृणान्तु परतम् मन्स्यन्ति त्वं महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महि तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते अभिहिता साङ्ख्ये बुद्धियोगे त्विमं शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धप्रहास्यसि नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य द्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन बहुशाखान्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमं पुष्पितं वाचं प्रवदन्त्यविपश्चितः वेदवादरतः पार्थ ज्ञानन्दस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पार्थचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते
त्रैगुण्य विषया भेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तु निर्योगक्षेममात्मवान् यावानर्थमुदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भो मा ते सङ्गोस्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद् धनञ्जय बुद्धौ शरणम् अन्विष कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्य योग कर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगम् अवास्यसि अर्जुनो वाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच व्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्ट स्थितप्रज्ञस्तदुच्यते दुःखेष्वद्विग्नमना सुखेषु विगतस्पृह वीतरागभयक्रोधः स्थितधि मुनिरुच्यते यः सर्वत्रानमि स्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्माङ्गानीव सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्यापि पश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ज्ञायतो विषयान् पुंसः सङ्गस्तेषु उपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तस्तु विषयानिन्द्रियशरण आत्मवशर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्न चेतसो याशु बुद्धि पर्यवतिष्ठिते न सति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणि विचरताम् यन्मनो नु विधीयते
तदस्य हरति प्रज्ञा वायुर्नामं निवाम्भसि तस्माद्यस्य महाबाहो विगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानां सा निशा पश्यतो मने अपूर्यमानम् अचला प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांसरति निःस्पृह निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा भ्रामिस्थितिः पार्थ नयनं प्राप्य विमोयति स्थित्वास्यां मन्दकालेऽपि ब्रह्मनिर्वाणमिच्छति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः अथ कर्मयोगो नाम तृतीयोऽध्यायः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चेत्य येन श्रेयोऽहम् आप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नद ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषो श्रुते न च संन्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि चातु तिष्ठत्य कर्म कृत् कार्यते यवशः कर्म सर्वप्रकृतिजर्गुणे कर्मेन्द्रियाणि संयम्य यहास्य मनसा स्मरन् इन्द्रियाणां विमूढात्मा मिथ्याचारस उच्यते यस्त्वेन्द्रियाणि मनसा नियम्यालभते जुन कर्मेन्द्रिय कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म जायो ह्य कर्मणः शरीरयात्रापि चरे न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धन तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचरम् प्रजाश्च प्रजापति अनेन प्रसविश्वत्वम् एष वोस्त्विष्टकामधो देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयतः श्रेयः परमवाप्सतः इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता कैर्दत्तान्न प्रदायैव योगुं तेन एव सह यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नान् भवन्ति भूतानि पर्जन्यात् अन्नसम्भव यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरं समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं प्रतिष्ठितं
एवं प्रवर्तितं चक्र नानुवर्तयः अधायुरिन्द्रियारामो मोघं पार्थं स जीवते यस्वात्मरति एव स्यात् आत्मतिष्ठस्य यद्याधरति स श्रेष्ठः तत्सदेवेतरोजना स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुषा पार्थ सर्वशः उत्सीदेयुर्मे लोका न कुर्यां कर्म चेदहं संकरस्य च कर्तास्याम् उपहन्यामि मां प्रज्ञा सत्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद्विंसं तथा सस्तः श्रिकीषु लोकसङ्ग्रहं न बुद्धिभेदं जनये अध्यानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरम् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताम्मिति मन्यते तत्त्ववित्सु महाबाहो गुणकर्मा विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नं विदो मन्दान् कृत्स्नं विचालये मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्निर्ममो भूत्वा यद्यस्वविगतशर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो न सूयन्तो उच्यन्ते तेऽपि कर्मभिः ये द्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढात्मान् विद्धि नष्टानचेतसा सदृशं तिष्ठते स्वस्या प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्यार्थे रागद्वेषो व्यवस्थित तयोर्न वशमागच्छेत् स्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनिश्चिता स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन उवाच अथ केनं प्रयुक्तोऽयं पापं च करति पुरुषः अनिच्छन्नपि वा श्रेयम् बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भव महाशनो महापाप्मा विद्ययेनमिह वैरिणम् आवृत्तं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेयं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर्न्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः
यो बुद्धि परसस्तु सह एवं बुद्धि परं भूत्वा संसव्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूप दुरासनम् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः अथ ज्ञानयोगो नाम चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वति योगं प्रोक्तवानहमव्ययं विवस्वान्मनविप्राह मनुरिक्षवाकविब्रवीत् एवं परम्परा प्राप्तम् एवं राजर्षयो विदु सकाले नेह महता योगो नष्ट परन्तपः स एवायं मयाधीत्य योग प्रोक्ता पुरातन भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन् अभव्यात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवात्मात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः दत्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोध मन्मया मामुपाश्रिता बहवो ज्ञानतपसा भूतामद्भावमागता ये यथा मां प्रपद्यन्ते तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुषा पार्थ सर्वश काङ्क्षन्तं कर्मणां सिद्धि यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टा गुणकर्म विभागश तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे इति मां योऽभिजानाति कर्म भिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्म किमकर्मेति कवयो व्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्षसे शुभात् कर्मणो यपि बोद्धव्यं बोद्धव्यं च विकर्मण अकर्मणश्च बोद्धव्यं गहना कर्मणो गति कर्मण्य कर्म यः पश्येत् अकर्मणं च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्
यस्य सर्वे ब्रह्मारम्भः कामसङ्कल्पवर्जिता ज्ञानादग्धकर्माणं तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतीर्थो निराशयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीयत चित्तात्मा त्यक्त सर्वपरिगृह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छा लाभसन्तुष्टो द्वन्द्वोऽतीतो विमत्सर समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतस यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नमपरि यज्ञं यज्ञेनैवापजोवति श्रोतादीनीन्द्रियाण्यन्ये संयमाग्निषि जुह्यति शब्दादीन्विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्याययज्ञानयज्ञाश्च यतयः संशितव्रता आपणे जुह्वति प्राणं प्राणे पानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपराणया अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकर्मश यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकेऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तमम् एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा समोक्ष्यसे श्रोतान्दीन् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञः परन्तप सर्वकर्माखिलं पार्थ ज्ञाने परसमायते तद्विद्धि प्रणिपातेन परिदर्शेन सेवया उपदेक्ष्यन्ति ते ज्ञानः ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्मानं पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात् मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत् नमः सर्वं ज्ञानप्लवेनैव विजिनं सन्तरिष्यसि यथैदांसि समित्वाग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रं निह विद्यते तत्स्वयं योगसंसिद्धि कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रिय ज्ञानं लब्ध्वा परा शान्तिम् अचिरेण आदिगच्छति अज्ञश्च शब्ददानश्च संशय आत्मा विनश्यति नायं लोकोऽस्मि न परो न सुखं संशय आत्मना
योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद्यज्ञानसम्भूतं स्थं ज्ञानासीनात्मना चित्त्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ परन्तप इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः अथ कर्मयोगो नाम पञ्चमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणां कृष्णं पुनर्योगं च संशसि यच्छेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसंन्यासी यो न द्वेषी न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात्त्वमुच्यते साङ्ख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डिता एकम् अप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत् साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखं माप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणादिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववेत् पश्यन् श्रवणन् स्पशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रं विवाम्भसा कायेन मनसा बुद्ध्या केवलरिन्द्रियरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ति सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयान् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्म फलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सकृतं विभु अज्ञानानामृतं ज्ञानं तेन मुह्यति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परं तद्बुद्धस्तदात्मानः तन्निष्ठास्तत्परायणा गच्छन्त्य पुनरावृत्तं ज्ञाननिर्दूतकल्मषा विद्याविनयसम्पन्ने ब्रह्मणि गविहस्तिनि शुनिशैव श्वपाके च पण्डिता समदर्शिना
इहैव तर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिता न पर्षेष् न प्रकृषेत् प्रियं प्राप्य नो द्विजित् प्राप्य चा प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद्यास्पर्शवसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शजा भोगा सुखयो नय एव च आद्यमन्तः कौन्तेय न ते शूरमते बुधः शक्नोति हैव यः सोढुं प्रक्षरीरविमोक्षणा कामक्रोधो भवं वेगं स युक्तः सुखी नर योऽन्तः सुखोऽन्तः रारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषा छिन्नद्वैधायतात्मानः सर्वभूता हिते रता कामक्रोधविमुक्तानां यतीनां यतचेतसाम् अभियो ब्रह्मनिर्वाणं वर्तते वैदितात्मना स्पर्शान् कृत्वा बहिर्बाह्याश् चक्षुषैवान्तरे भ्रुवो प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियं मनो बुद्धि मनिर्मोक्षपरायण विगते इच्छा भयं क्रोधा यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं पृच्छति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम पञ्चदश पञ्चमो अध्यायः अथ ज्ञानयोगो नाम षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्नी च शास्त्रिया यं सन्न्यासमिति प्राहुर्योगं तं विदिति पाण्डव नन्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्म संलज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते उद्भरेदात्मनात्मानं नात्मानम् अवसादये आत्मैव ह्यात्मनो बन्धुर् आत्मैव रिपुरात्मना बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजित अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्णात्मकाञ्चन सुहृन्मित्रान्युदासीनम् मध्यस्तद्वेष्यबन्धुषु
साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युयुञ्जति सततम् आत्मानं रहसि स्थित एकाकी यत चित्तात्मा निराशीरप्रहिगृह शुचौ देशे प्रतिष्ठाप्य स्थिरमात्मानमात्मना नाशुचितं नाति नीचं शैलाजिनकोशुकोत्तरं तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रिय उपविश्यासने युञ्ज्यात् योगमात्मा विशुद्धये समं काय शिरो ग्रीवं धारयन्नाचलं स्थिरं समप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी हृदस्थित मनसंयम्य मच्चित्तो युक्त आसीत मत्परा युञ्जन्नैवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थाम् अधिगच्छति नात्यशनस्तस्तु योगस्ति न चैकान्तम् अनश्नः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नस्य बोधस्य योगी विदति दुःखः यदा विनियतं चित्तम् आत्मन्येवावपश्यते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोममा स्मृता योगिनो यत चित्तस्य युञ्जते योगमात्मना यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र सेवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिराहयमनिन्द्रियं वेति यत्र न शैवायं स्थितश्चरति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं तत यस्मिन् स्थितो न दुःखेन गृह्णापि विशाल्यते तं विद्या दुःखसंयोग वियोगं योगसंहितम् सनिश्चयेन योक्तव्यो योगो निर्वाणचेतसा सङ्कल्प प्रभवान् सामत्यक्त्वा सर्वानशेषत मनस्वैवेन्द्रियाग्रामं विनियम्य समन्तत शनैरुपरमे बुद्ध्याद् धृति गृहीतया आत्मसंसं मनः कृत्वा न कश्चिदपि चिन्तये यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्ये वशम्निये प्रशान्तमनसंयेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषं सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्तथात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनं यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थित सर्वथा वर्तमानो
सयोगी मयि वर्तते आत्मोपम येन सर्वत्र समं पश्यति योर्जुन सुखं वा यदि वा दुःखं सयोगी परमो मत अर्जुन उवाच योयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात्स्थितं शिरा चञ्चलं हि मनः कृष्ण परमार्थी बलवद्दृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्कृतं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मति वैश्यात्मानं तु यतता शक्यो वाक्तुपायत अर्जुन उवाच अयति श्रद्धयोपेतो योगच्चलति मानसा अप्राप्य योग संसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भय विश्रस्य छिन्ना छिन्ना भ्रमिव निश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेतुम् अर्हस्य शेषतः तदन्यः संशयास्यास्य चेता न युवपद्यते श्रीभगवानुवाच पार्थने वैहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् अनुष्ठित्वा शाश्वती समा शुषिणां श्रीमतां गेः योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमता एतद्धि दुर्लभतरं लोके जन्म यदि दृशं तत्र तं बुद्धिसंयोगं लभते पौरदेहिकं यतदे च ततो भूयः संसिद्धो गुरु नन्दन पूर्वाभ्यासेन तेनैव प्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रायणाद्यतमानस्तु योगी संशुद्धकल्मष अनेकजन्म संसिद्ध ततो याति परां गतिं तपस्वी व्योधिको योगी ज्ञानी व्योऽपि मतोऽधिक कर्मीभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तमोहता श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम षष्ठमोऽध्यायः हरिः ओम् तत्सत्